सदञ्चितमुदञ्चितनिकुञ्चितपदं जलजलं चलितमञ्जुकटकम् पतञ्जलिदृगञ्जनमनञ्जनमचञ्चलपदं जननभञ्जनकदम् कदम्बरुचिमम्बरवसम्परममम्बुदकदम्बकविडम्बकगलम् चिदम्बुधिमणिम्बुदहृदम्बुजरविं परचिदम्बरनटं हृदि भजे हरं त्रिपुरभञ्जनमनन्तकृतकङ्कणमखण्डदयमन्तरहितम् विरिञ्चि सुरसंहति पुरन्दर विचिन्तितपदं तरुणचन्द्रमकुटम् परं पदविकुम्बितयमं वसितमण्डिततनुं मदनवञ्चन परम् चिरन्तनममुं प्रणवसञ्चितनिधिं परचिदम्बरनटं हृदि भजे अनन्तमखिलं जगदभङ्गगुणतुङ्गममतं धृतवितुं सुरसरीत् तरङ्गनिकुरुम्बधृतिलं पटजटं शमनढम्भसुहरं भवहरम् शिवं दशदिगन्तरविजृम्भितकरं करलसमृगशिशुं पशुपतिम् हरं शशिधनञ्जय पतङ्गनयनं परचिदम्बरनटं हृदि भजे अनन्तनवरत्नविलसत्कटककिङ्किणिझलं जलजलं जलरवम् मुकुन्दविधिहस्तगतमद्दललयध्वनिधिमिद्धिमितनर्तनपदम् शकुन्तरथवर्हिरतनन्दिमुखभृङ्गिरिटिसन्धनिकटम् सनन्दसनकं प्रमुखवन्दितपदं परचिदम्बरनटं हृदि भजे नन्दमहसं त्रिदशवन्द्यचरणं मुनिहृतन्तरवसन्तममलम् कबन्धवियदिन्द्वनिगन्धवहवह्निमखबन्धुरविमञ्जुवपुषम् अनन्तविभवं त्रिगजदन्तरमणिं त्रिनयनं त्रिपुरखण्डनपरम् सनन्दमुनिवन्दितपदं सकरुणं परचिदम्बरनटं हृदि भजे अचिन्त्यमणिवृन्दरुचिबन्धुरगलं कुरितकुन्दनिकुरुम्बधवळम् मुकुन्दसुरबृन्दबलहन्तृकृतवन्दनलसन्तमहिकुण्डलधरम् अकम्पमनुकम्पितरतिं सुजनमङ्गलनिधिं गजगरं पशुपतिम् धनञ्जयनुतं प्रणतरञ्जनपरं परचिदम्बरनटं हृदि भजे परं सुरवरं पुरहरं पशुपतिं जनितदन्तिमुखषण्मुखममुम् मृडं कनकपिङ्गलजटं सनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्गमनसं जलधि जन्मगरलं कवलयन्तमतुलं गुणनिधिम् सनन्दवरदं शमितमिन्दुवदनं परचिदम्बरनटं हृदि भजे अजं क्षितिरथं भुजङ्गपुङ्गवगुणं कनकशृङ्गिधनुषं करलस कुरङ्गभृतृटङ्कपरशुं रुचिरकुङ्कुमरुचिं डमरुकं च धदतम् मुकुन्दविशिखं नमदवन्द्यफलदं निगमवृन्दतुरगं निरुपमम् सचण्डिकममुं झटिति संहृतपुरं परचिदम्बरनटं हृदि भजे अनङ्गपरिपन्थिनमजं क्षितिधुरन्धरमलं करुणयन्तमखिलम् ज्वलन्तमनलं दधतमन्तकरिपुं सततमिन्द्रसुरवन्दितपदम् उदञ्चदरविन्दकुलबन्धुशतबिम्बरुचि संहति सुगन्धिवपुषम् पतञ्जलिनृतं प्रणवपञ्जरशुकं परचिदम्बरनटं हृदि भजे इति स्तवममुं भुजगपुङ्गवकृतं प्रतिदिनं पठति य कृतमुख
सध प्रभुपदद्वितय दर्शन पदं सुललितं चरण शृङ्गरहितम् सरप्रभव सम्भव हरिपति हरिप्रमुख दिव्यनुत शङ्कर पदम् स गच्छति परं नत जनुर्जलनिधिं परम दुःख जनकं दुरितदम्